ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। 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 ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्।
ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि
तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे
नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मने विद्महे नीलांगाय धीमहि तन्नः शनिः प्रचोदयात्।